तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ డేట్కి మేము కొంటాం శర్మ గోల్డ్ కంపెనీ పాశాంకుశేక్షుకో దండ పద్మమాలాల సత్కరా దృష్టాత్వాం ముముహుర్దేవా ప్రణేముర్విగత జ్వరాః తుష్ణువుః శ్రీ మహాలక్ష్మీం లలితాం వైష్ణవీం పరాం శ్రీదేవాః ఉవాచ जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः व्याससर्ज विराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यंत्रतंत्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जयाललिता पांचाली रमातन्यै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनै वञ्चन्दयामास संधरैः स्थावकामे भविष्यन्ति श्रीयशोधर्मसंभृताः विद्याविनयसंपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः
तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूह तेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः याससर्जविराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जयाललिता पांचाली रमातन्यै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनै वञ्चन्दयामास संधरैः स्थावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसंपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः
चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंडपद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरी श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः व्याससर्ज विराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यंत्रतंत्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पांचाली रमातन्यै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनैवं चन्दयामास संधरैः स्थावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसंपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः
ध्यानम् चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंडपद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरी श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहनादिशः कर्णाभुजसुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमोन्नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमोन्नमः याससर्जविराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमोन्नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमोन्नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमोन्नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमोन्नमः कंभरायै सर्वविद्याभरायै ते नमोन्नमः जयाललिता पांचाली रमातन्यै नमोन्नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनै वञ्चन्दयामास संदरैः स्थावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसंपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः
ध्यानम् चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहनादिशः कर्णाभुजसुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमोन्नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमोन्नमः याससर्जविराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमोन्नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमोन्नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमोन्नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमोन्नमः कंभरायै सर्वविद्याभरायै ते नमोन्नमः जयाललिता पांचाली रमातन्यै नमोन्नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनै वञ्चन्दयामास संदरैः स्थावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसंपन्ना निरोगादीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः
महत्तेज तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः व्याससर्ज विराजं च ततोजं विष्णुमीश्वरम् रुदं तथा सुराग्राश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जयाललिता पांचाली रमातन्यै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसनै वञ्चन्दयामास संधरैः स्थावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसंपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदानानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यमृद्धिमुत्तमां च लभेन्नरः।